श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ सप्तविंशतितमोऽध्यायः। மூன்றாவது ஸ்கந்தம் 27வது அத்தியாயம். மோட்சத்தை அடையும் உபாயம். ஸ்ரீ பகவானுவாச்ச பிரகிருதிஸ்தோபி புருஷோ नाज्यते प्राकृतैर्गुणैः अविकारात् अकर्तृत्वात् निर्गुणत्वात् जलार्कवत् स एष यर्हि प्रकृतेर्गुणेष्वभिविषज्यते अहङ्क्रिया विमूढात्मा कर्तास्मीत्यभिमन्यते तेन संसारपदवीम् अवशोभ्येत्य निर्वृतः प्रासङ्गिकैः कर्मदोषैः सदसन्मिश्रयोनिषु अर्थे ह्यविद्यमानेऽपि संसृतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्नेनर्तागमो यथा अत एव शनैश्चित्तं प्रसक्तम् असतां पति भक्तियोगेन तीव्रेण विरक्त्या च नयेद्वशं यमादिभिर्योगपदैरभ्यसन् श्रद्धयान्वितः मयि भावेन सत्येन मत्कथाश्रवणेन च सर्वभूतसमत्वेन निर्वैरेणाप्रसङ्गतः ब्रह्मचर्येण मौनेन स्वधर्मेण बलीयसा यदृच्छयोपलब्धेन सन्तुष्टो मितभुङ्मुनिः विविक्तशरणः शान्तो मैत्रः करुण आत्मवान् सानुबन्धे च देहेऽस्मिन् अकुर्वन् असदाग्रहं ज्ञानेन दृष्टतत्त्वेन प्रकृतेः पुरुषस्य च निवृत्तबुद्ध्यवस्थानो दूरीभूतान्यदर्शनः उपलब्ध्यात्मनात्मानं चक्षुषेवार्कम् आत्मदृक् मुक्तलिङ्गं सदाभासमसति प्रतिपद्यते सदो बन्धुमसचक्षुः सर्वानुस्यूतमद्वयं यथा जलस्थ आभासस्थलस्तेनावदृश्यते स्वाभासेन तथा सूर्यो जलस्थेन दिवि स्थितः एवं त्रिवृदहङ्कारो भूतेन्द्रियमनोमयैः स्वाभासैर्लक्षितोऽनेन सदाभासेन सत्यदृक् भूतसूक्ष्मेन्द्रियमनो बुद्ध्यादिष्विह निद्रया लीनेष्वसति यस्तत्र विनिद्रो निरहङ्क्रियः मन्यमानस्तदात्मानं अनष्टो नष्टवन्मृषा नष्टेऽहङ्करणे द्रष्टा नष्टवित्त इवातुरः एवं प्रत्यवमृष्यासौ आत्मानं प्रतिपद्यते साहङ्कारस्य द्रव्यस्य योऽवस्थानमनुग्रहः देवहूतिरुवाच पुरुषं प्रकृतिर्ब्रह्मन् न विमुञ्चति कर्हि चेत्
अन्योन्यापाश्रयत्वाच्च नित्यद्वाधनयो प्रभो यथा गन्धस्य भूमेश्च न भावो व्यतिरेकतः अपाम्रसस्य च यथा तथा बुद्धेः परस्य च अकर्तुः कर्मबन्धोऽयं पुरुषस्य यदाश्रयः गुणेषु सत्सु प्रकृतेः कैवल्यं तेष्वतः कथम् क्वचित् तत्त्वावमर्षेण निवृत्तं भयमुल्बणम् अनिवृत्तनिमित्तत्वात् पुनः प्रत्यवतिष्ठते श्रीभगवानुवाच अनिमित्तनिमित्तेन स्वधर्मेणामलात्मना तीव्रया मयि भक्त्या च श्रुतसंहृतया चिरं ज्ञानेन दृष्टतत्त्वेन वैराग्येन बलीयसा तपोयुक्तेन योगेन तीव्रेणात्मसमाधिना प्रकृतिः पुरुषस्येह दह्यमानात्वहर्निशम् तिरोभवित्रीशनकैरग्नेर्योनिरिवारणिः भुक्तभोगा परित्यक्ता दृष्टदोषा च नित्यशः नेश्वरस्याशुभं धत्ते स्वे महिम्निस्थितस्य च यथा ह्यप्रतिबुद्धस्य प्रस्वापो बह्वनर्थभृत् स एव प्रतिबुद्धस्य न वै मोहाय कल्पते एवं विदिततत्त्वस्य प्रकृतिर्मयि मानसं युञ्जतो नापकुरुत आत्मा रामस्य कर्हि चेत् यदैवमध्यात्मरतः कालेन बहुजन्मना सर्वत्र जातवैराग्य आब्रह्मभुवनान् मुनिः मद्भक्तः प्रतिबुद्धार्थो मत्प्रसादेन भूयसा निःश्रेयसं स्वसंस्थानं कैवल्याख्यं मदाश्रयं प्राप्नोति हाञ्जसा धीरः सदृशा छिन्नसंशयः यद्गत्वा न निवर्तेत योगी लिङ्गात् विनिर्गमे यदा न योगोपचितासु चेतो मायासु सिद्धस्य विसज्जतेऽङ्ग अनन्यहेतुष्वथ मे गतिः स्याद् आत्यन्तिकी यत्र न मृत्युहासः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कपिलोपाख्याने नाम 27 हरे नमः हरे नमः हरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द।